हरे श्रीनिवास। पापोत्पातविमोचनाय, पापोत्पातविमोचनाय, रुचिरैश्वर्याय मृत्युञ्जय, रुचिरैश्वर्याय मृत्युञ्जय। स्तोत्रध्याननतिप्रदक्षिणसपर्या, स्तोत्रध्याननतिप्रदक्षिणसपर्या, लोकनाकर्णने, लोकनाकर्णने। जिह्वा चित्तशिरोऽङ्घ्रिहस्तनयन, जिह्वा चित्तशिरोऽङ्घ्रिहस्तनयन, श्रोत्रैरहं प्रार्थितो, श्रोत्रैरहं प्रार्थितो, मामाज्ञापय तन्निरूपय मुहुः, मामाज्ञापय तन्निरूपय मुहुः, मामेव मामेव च, मामेव मामेव च। पापोत्पातविमोचनाय, रुचिरैश्वर्याय मृत्युञ्जय, स्तोत्रध्याननतिप्रदक्षिणसपर्या, लोकनाकर्णने। जिह्वा चित्तशिरोऽङ्घ्रिहस्तनयन, श्रोत्रैरहं प्रार्थितो, मामाज्ञापय तन्निरूपय मुहुः, मामेव मामेव च। गाम्भीर्यं परिखापदङ्घनधृतिः, गाम्भीर्यं परिखापदङ्घनधृतिः, प्राकारमुद्यद्गुणस्तोमश्चाप्तबलम्, प्राकार उद्यद्गुणस्तोमश्चाप्तबलम्, घनेन्द्रियचयो द्वाराणि देहे स्थितः, घनेन्द्रिचयो द्वाराणि देहे स्थितः। विद्यावस्तुसमृद्धिरित्यरखिला, विद्यावस्तुसमृद्धिरित्यखिला, सामग्री समेते सदा, सामग्री समेते सदा, दुर्गातिप्रियदेवमामकमनो, दुर्गातिप्रियदेवमामकमनो, दुर्गे निवासं कुरु, दुर्गे निवासं कुरु। गाम्भीर्यं परिखापदं घनधृतिः, प्राकार उद्यद्गुणस्तोमश्चाप्तबलम्, घनेन्द्रियचयो द्वाराणि देहे स्थितः, विद्यावस्तुसमृद्धिरित्यखिल सामग्री समेते सदा, दुर्गातिप्रियदेवमामकमनो, दुर्गे निवासं कुरु। मा गच्छस्त्वमितस्ततो गिरिशभो, मा गच्छस्त्वमितस्ततो गिरिशभो, मय्येव वासं कुरु, मय्येव वासं कुरु, स्वामिन्नादिकिरातमामकमनः, स्वामिन्नादिकिरातमामकमनः, कान्तारसीमान्तरे, कान्तारसीमान्तरे, वर्तन्ते बहुशो मृगा मदजुषो, वर्तन्ते बहुशो मृगा मदजुषो, मात्सर्यमोहादयः, मात्सर्यमोहादयः, तान् हत्वा मृगया विनोदरुचिता, तान्। तान् हत्वा मृगया विनोदरुचिता लाभञ्च सम्प्राप्स्यसि। लाभञ्च सम्प्राप्स्यसि। मा गच्छस्त्वमितस्ततो गिरिशभो मय्येव वासं कुरु। स्वामिन्नादिकिरातमामकमनः कान्तारसीमान्तरे। वर्तन्ते बहुशो मृगा मदजुषो मात्सर्यमोहादयः। तान् हत्वा मृगया विनोदरुचिता लाभञ्च सम्प्राप्स्यसि। करलग्नमृगः करीन्द्रभङ्गो करलग्नमृगः करीन्द्रभङ्गो घनशार्दूलविखण्डनोऽस्तजन्तुः घनशार्दूलविखण्डनोऽस्तजन्तुः गिरिशो विशदाकृतिश्च गिरिशो विशदाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतोभिः। चेतः कुहरे पञ्चमुखोऽस्ति मे कुतोभिः। करलग्नमृगः करीन्द्रभङ्गो घनशार्दूलविखण्डनोऽस्तजन्तुः गिरिशो विशदाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतोभिः। छन्दःशाखिशिखान्वितैर्द्विजवरैः छन्दःशाखिशिखान्वितैर्द्विजवरैः संसेविते शाश्वते संसेविते शाश्वते सौख्यापादिनिखेदभेदिनी सौख्यापादिनिखेदभेदिनी सुधासारैः फलैर्दीपिते सुधासारैः फलैर्दीपिते। चेतः पक्षिशिखामणे त्यज वृथा चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलम् सञ्चारमन्यैरलम्। नित्यं शङ्करपादपद्मयुगलीनीडे नित्यं शङ्करपादपद्मयुगलीनीडे विहारं कुरु विहारं कुरु। छन्दःशाखिशिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनिखेदभेदिनि सुधासारैः फलैर्दीपिते। चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलम् नित्यं शङ्करपादपद्मयुगलीनीडे विहारं कुरु। हरे श्रीनिवास।